ಅಗ್ರಿಮ ಕಾರ್ಯಕ್ರಮ ಗಾರ್ಗಿ ಯಾಜ್ಞವಲ್ಕಯೋ ಸಂವಾದ ನಾಟಕಂ ಚತುರ್ಥ ಕಕ್ಷಾ ಬಾಲಾ ಕೃತವಂತಃ. ತ್ರೇತಾಯುಗೆ ಜನಕ ಮಹಾರಾಜ ರಾಜರ್ಷಿ ಆಸೀತ್. ಸಹ ಧನಿಕ ಆಸೀತ್. ತಸ್ಯ ಆಸ್ಥಾನೆ ಬಹವಃ ಜ್ಯೇಷ್ಠಾಃ ಜ್ಞಾನಿನಃ ಆಸನ್. ತತ್ವ ಜ್ಞಾನಸ್ಯ ವಿಷಯೆ ಬಹುಧಾ ಚರ್ಚಾ ಪ್ರಚಲಿತಿ ಸ್ಮ. ತಥಾ ಏಕಸ್ಮಿನ್ ಸಂದರ್ಭೆ ತಸ್ಯ ಆಸ್ಥಾನಂ ಆಗತಃ ಬ್ರಹ್ಮಜ್ಞಾನಿಂ ಯಾಜ್ಞವಲ್ಕ್ಯಸ್ಯ ಸಹ ಮಿಥಿಲೇ ಸ್ಥಿತೆ ಗಾರ್ಗಿಹಿ ಇತಿ ತತ್ವಜ್ಞಾನ್ಯೋಃ ಸಂಭಾಷಣಂ ಅತ್ಯಂತಂ ಪ್ರಸಿದ್ಧಃ ಸಂವಾದಃ. ಗಾರ್ಗ್ಯಾಃ ವಿದ್ವತ್ತಾ ಅನೇನ ಸಂವಾದೇನ ಅವಗಮ್ಯತೆ. ಗಾರ್ಗೆ ಮತ್ತು ಯಜ್ಞವಲ್ಕಲ ಸಂವಾದವನ್ನು ಮಕ್ಕಳು ಈಗ ಪ್ರದರ್ಶನ ಮಾಡಲಿದ್ದಾರೆ. ನಮಗೆಲ್ಲ ಗೊತ್ತಿರುವ ಹಾಗೆ ಈಗೆಲ್ಲ ಹೇಳ್ತಾರೆ ಮಹಿಳೆಯರಿಗೆ ವಿದ್ಯೆ ಇರಲಿಲ್ಲ ಮೊದಲ ಕಾಲದಲ್ಲಿ ಅಂತ. ಆದರೆ ಗಾರ್ಗೆ ಆಗಿನ ಕಾಲದಲ್ಲೇ ತುಂಬ ಜ್ಞಾನವನ್ನು ಪಡೆದಂಥವಳಾಗಿದ್ದು ಅವರ ಸಂವಾದವನ್ನು ಈ ನಾಟಕದ ಮೂಲಕ ನಾವು ನೋಡೋಣ. ಅಸ್ತು, ಇದಾನಿಂ ನಾಟಕಂ ಪಶ್ಯಾಮಃ. ಗಾರ್ಗಿ ಯಜ್ಞವಲ್ಕಲಯೋಃ ಸಂವಾದಂ. ನಮಸ್ಕಾರಾಃ. ಭವಂತಃ ಸರ್ವೇ ಅಪಿ ಗಾರ್ಗಿ ವಾಚಕ್ನವೀ ಇತಿ ನಾಮ ಶ್ರುತವಂತಃ ಖಲು? ಶ್ರುತವಂತಃ ಚೇತ್ ಉತ್ತಮಂ, ನೋ ಚೇತ್ ಅದ್ಯ ತಸ್ಯಾಃ ವಿಷಯೆ ಜ್ಞಾಸ್ಯಾಮಃ. ತತಃ ಪೂರ್ವಂ ಮಮ ಏಕಃ ಪ್ರಶ್ನಃ. ಇದಾನಿಂ ವಯಂ ಕಸ್ಮಿನ್ ಯುಗೆ ಸ್ಮಃ? ಆಂ ಸತ್ಯಂ, ಇದಾನಿಂ ವಯಂ ಕಲಿಯುಗೆ ಸ್ಮಃ. ಗಾರ್ಗ್ಯಾಃ ವಿಷಯೆ ಜ್ಞಾತುಂ ವಯಂ ತ್ರೇತಾಯುಗೆ ಪರಿಕ್ರಮಣಂ ಕುರ್ಮಃ. ಗಾರ್ಗಿ ವಚಕ್ನು ಮುನೇಃ ವಂಶೇ ಜಾತ, ಅತಃ ತಸ್ಯಾಃ ನಾಮ ಗಾರ್ಗಿ ವಾಚಕ್ನವಿ. ಏತಸ್ಯಾಃ ಲಘುವಯಸಿ ಏವ ವೈದಿಕಗ್ರಂಥೇಷು ತತ್ವಜ್ಞಾನೆ ಚ ಆಸಕ್ತಿಃ ಆಸೀತ್. ಅನೇಕಾಸು ಬೌದ್ಧಿಕಚರ್ಚಾಸು ಪುರುಷೈಃ ಸಹ ಅಪಿ ವರ್ಧತೆ ಸ್ಮ. ಪ್ರಸಿದ್ಧ ತತ್ವಜ್ಞಾ ಇತಿ ಗೌರವಾನ್ವಿತ ಆಸೀತ್. ಗಾರ್ಗ್ಯಾಃ ಉಲ್ಲೇಖಾಃ ಋಗ್ವೇದೆ ದ್ರಷ್ಟುಂ ಶಕ್ಯಾಃ. ಏತಸ್ಯಾಃ ಜ್ಞಾನವಿಷಯೆ ಅವಗಂತುಂ ಅಧುನಾ ವಯಂ ಸಾಕ್ಷಾತ್ ಮಿಥಿಲಾಯಾಃ ರಾಜ್ಞಃ ಜನಕಸ್ಯ ಆಸ್ಥಾನಮೇವ ಗಚ್ಛಾಮಃ. ರಾಜಾ ಕಿಂಚನ ಯಜ್ಞಂ ಕುರ್ವನ್ ಅಸ್ತಿ ತದಂಗತಯಾ ದಾನಾದೀನಪಿ ಕರೋತಿ. ಸ್ವತಃ ರಾಜರ್ಷೇಃ ಅಸ್ಯ ಆಸ್ಥಾನೆ ವಿದ್ವದ್ಗೋಷ್ಠಿ ಪ್ರಚಲತಿ. ವಯಂ ಗಚ್ಛಾಮಃ ಕಿಲ? ಮಿಥಿಲಾಯಾಃ ಮಹಾಜನಾಃ ಸಾವಧಾನೇನ ಶೃಣ್ವಂತು. ಅದ್ಯ ಮಹಾರಾಜೇನ ನಿಶ್ಚಿತಃ ಮಹಾಯಜ್ಞಸ್ಯ ಸಮಾಪ್ತಿ ದಿನಂ. ಏತಂ ಉದ್ದಿಶ್ಯ ಆಯೋಜಿತ ವಿದ್ವತ್ ಸಭಾಂ ಅಸ್ಮಾಕಂ ಮಹಾರಾಜಃ ಮಿಥಿಲಾಧೀಶಃ ರಾಜಶ್ರೀ ಜನಕ ಮಹಾರಾಜಃ ಆಗಚ್ಛನ್ನಸ್ತಿ. ಸ್ವಸ್ತಿರ
कुरुपाञ्चालवेदाध्यायिनः भवतः सर्वान् दृष्ट्वा सन्तोषम् अनुभवामि। भवत्सु उत्कृष्टं ज्ञानं यस्य अस्ति तादृशस्य वेदज्ञस्य कृते पुरस्काररूपेण 1000 धेनुः दातुम् इच्छामि। तत्र प्रत्येकधेनोः शृङ्गयोः 10 सुवर्णनाणकानि बद्धानि भवन्ति। एतत् प्राप्तुं ज्ञानिनः अग्रे आगच्छन्तु। शिष्य सामश्रव, एताः गाः स्वीकृत्य अस्माकम् आश्रमं गच्छन्तु। अस्तु गुरुदेव, अहम् अस्माकं मित्राणि अपि वदामि, वयं सर्वे मिलित्वा नेष्यामः। याज्ञवल्क्य, भवान् आत्मानं परमज्ञानी इति चिन्तयति वा? अहम् अत्युत्तम इति न वदामि, परन्तु मम आश्रमे छात्रेभ्यः दातुं दुग्धस्य अपेक्षा अस्ति, अतः गावः आवश्यकाः। भवन्तः मम परीक्षां कर्तुम् अर्हन्ति। अहं पुरोहितस्य पुत्रः अश्वलः, मया प्रष्टव्यम् अस्ति। सर्वस्यापि मरणम् अस्ति, दानेन मरणं जेतुं शक्नुमः वा? सर्वमपि मृत्युवशम् अस्ति। अग्निदेवतायाः आराधनेन, वाण्याः च आराधनेन मृत्युः जेतुं शक्यः। जरत्कारुगोत्रीयः अर्थभागः अहं। ग्रहाः कति सन्ति? अतिग्रहाः च कति सन्ति? ग्रहणसामर्थ्ययुक्तानि इन्द्रियाणि अष्टौ, तेषां नियन्त्रणं ये कुर्वन्ति ते रसरूपादयः अष्ट अतिग्रहाः। लाह्यपुत्रः बुद्ध्यो अहम्। मम प्रश्नः एवम् अस्ति, पुरा पद्रदेशे लब्धः गन्धर्वः मां पृष्टवान् पारीक्षितः कुत्र अस्ति इति। अश्वमेधयज्ञं ये कृतवन्तः ते कञ्चित् पुण्यलोकं प्राप्नुवन्ति, तन्नाम वायौ भूत्वा ते जगति सर्वत्र सञ्चरन्ति। अहं शक्तचाक्रायणः, मम प्रश्नस्तु सर्वान्तर्यामि आत्मा कुत्र भवति, स च कथं भवति? भवतः अन्तरङ्गे विद्यमानः एव सर्वान्तर्यामि आत्मा। पञ्चप्राणेषु स्थित्वा नानाक्रियाः यः करोति सः आत्मा परमात्मा च। कोलः कौशितकेयः अहं, साक्षात् अपरोक्षः सर्वान्तर्यामि ब्रह्म। तद्विषये कथयतु। बुभुक्षा, पिपासा, शोकः, मोहः, वार्धक्यम् एतान् सर्वान् अतिरिच्य स्थितः ब्रह्म एव सर्वान्तर्यामि, भवतः शरीरे विद्यमानः आत्मा। वचक्नु महर्षे पुत्री, वचक्नवी गार्गी अहम्। मम प्रश्नस्तु पृथ्वी जलेन व्याप्ता अस्ति, जलं केन व्याप्तं भवति? वायुना। वायुः अन्तरिक्षेण। अन्तरिक्षः? गन्धर्वलोकेन। गन्धर्वलोकः? आदित्यलोकेन अथवा सूर्येण। सूर्यः? चन्द्रेण। चन्द्रः? नक्षत्रेण। नक्षत्रं? देवलोकेन। देवलोकः? इन्द्रलोकेन। इन्द्रलोकः केन व्याप्तः? प्रजापतिलोकेन। प्रजापतिलोकः? हिरण्यगर्भः अथवा ब्रह्मलोकेन। ब्रह्मलोकः केन व्याप्तः? पर्याप्तं गार्गी, इतोपि अग्रे गमनं मास्तु, भवत्याः मनः सन्तोलनं विनश्यति, ब्रह्मज्ञानं सर्वे प्राप्तुं न शक्नुवन्ति, तर्केण प्राप्तुं न शक्यं तत्। अरुणे पुत्रः उद्दालकः अहम्। अधुना मम प्रश्नस्य उत्तरं वदतु।
मन्द्रदेशस्य पतञ्जलकपेः गृहे कश्चन गन्धर्वः आसीत्। सः जन्म पुनर्जन्मनो विषये किमपि उक्तवान्। तद्विषये वदत्। वायुसूत्रः वायुः एव अस्मिन् जन्मनि पुनर्जन्मनि च मिलित्वा भवतः। अन्तर्यामी इत्युक्ते को अर्थः? स्वतः आत्मा एव अन्तर्यामी। इदानीम् अहं प्रश्नद्वयं पृच्छामि, त्वयोः उत्तरम् एषः ददाति चेत् एतं जेतुं भवन्तः न शक्नुवन्ति। प्रश्नार्थं सभायाः अनुमतिम् इच्छामि। स्वर्गलोकात् परं पृथ्व्याः अधः द्वयोर्मध्ये भूत भविष्यत्। वर्तमानकालेषु यद् भवति तत् केन व्याप्तमस्ति? तत् सर्वमपि आकाशेनैव व्याप्तम्। आकाशः केन व्याप्तः? अक्षरादेव आकाशः व्याप्तः। एतदक्षरं न दृश्यते, श्रूयते च, परन्तु सर्वं पश्यति शृणोति च। पूज्य ब्राह्मणाः भवन्तः एतं नमस्कुर्वन्ति इति भवतां भाग्यमेव। भवन्तः कदापि ब्रह्मज्ञानिनम् एतं पराजेतुं न शक्नुवन्ति। हार्गी, भवत्याः ज्ञानमपि बहु श्लाघये। इतः परं भवती मिथिलायाः जनकस्य आस्थाने नवरत्नम् इति प्रसिद्धिं प्राप्नोति। जनाः भवत्याः ज्ञानं प्रशंसन्ति। एवं जनकमहाराजस्य आस्थाने नवरत्नेषु अन्यतमत्वेन गार्गीवाचकनवी अभवत्। अपारज्ञानसम्पदः निधिः सा। एतस्याः रचनाः आश्वलायन गृह्यसूत्रेषु दृश्यन्ते। गार्गी याज्ञवल्क्यसंवादः बृहदारण्यकोपनिषदि दृश्यते। अस्माकं परम्परा, इतिहासः इत्यादिविषये अस्माकं पूर्वजानाम् अपरिमितज्ञानं दृष्ट्वा अहं बहु आनन्दम् अनुभवामि। सर्वेभ्यः धन्यवादाः। बालानां परिचयः सत्यादीशः, जयन्तः, कीर्तना, अभिरामः, ऋत्विकः, अर्जुनश्रीराम, विष्णुतीर्थ, शोभितः, अर्चितः, अनुजः, गौतमः, अर्जुनपलिमार्, परीक्षित। एतस्य नाटकस्य निर्देशकी शशिरेखा भगिनी। धन्यवादाः छात्राः।